श्री अग्निभैरवस्वामी अष्टस्तोत्र अभयाङ्को वराकश्च शशाङ्ककृतशेखरः लेखो लिप्यो विलापी च प्रतापी प्रमथाधिपः अमूर्तो मूर्तिमान्मूर्ति स्तुरीयस्तमसः परः अजेयः सर्वजिज्ञेता अक्षरात्मा क्षयोक्षयः अगण्यमहिमा सिन्धुः श्रुतो मे बहुधा विभो तस्य नामान्यनन्तानि प्रयुतान्यर्बुदानि च अतिवंशप्रभूतात्मा पसोत्तमवन्दितः आत्मवासीविधेयात्मा ह्यत्रिवंशविवर्धनः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मृतिन्यस्तपादः कृतिवासाः कृपाकरः अद्भुतोऽनन्तवरदः अनसूयुः प्रियंवदः अत्रिपुत्रो अग्निगर्भश्च अभूतो अनन्तविक्रमः आवर्तनाभिरोमालि वलित्रययुतोधरः विषङ्कटकटिन्यस्तवाचालमणिमेखलः अखण्डबोधोऽखण्डात्मा घण्टामण्डलमण्डितः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः इति श्रीशान्तमहर्षिविरचिता श्री, श्री अग्निभैरवस्वामी अष्टस्तोत्र सम्पूर्णम्